नाट्यशास्त्रस्य महावाक्यता इति अयं विषयः निर्धारितः वर्तते। तत्र पदद्वयं वर्तते, नाट्यशास्त्रं महावाक्यं च। तत्र महावाक्यं नाम किं, नाट्यशास्त्रं नाम किम् इति विचारः अस्माभिः आदौ करणीयः। नाट्यशास्त्रं नाम ग्रन्थविशेषः भरतमुनि प्रणीतः 36 अध्यायात्मकः। केचन आचार्याः कथयन्ति यत् नाट्यवेदः नाट्यशास्त्रम् इति पर्यायत्वेन ग्राह्यम्। अभिनवगुप्तस्य मम तावद् इयं मतिर्वर्तते यत् नाट्यवेदः अन्यत्, नाट्यवेदः भिन्नः, नाट्यशास्त्रं नाम भिन्नम्। यतो हि वेदो हि नाम शाश्वतिकं ज्ञानम्। तो नाट्यस्य वेदः नाट्यस्य शाश्वतिकं ज्ञानं, तच्च नाट्यस्य ज्ञानं वर्तते तत्तु नाट्यशास्त्रस्य प्रतिपाद्यो विषयः वर्तते। अतएव नाट्यशास्त्रस्य नाट्यवेदस्य च प्रतिपाद्य प्रतिपादक भाव संबंधो वर्तते। नाट्यशास्त्रं नाम नाट्यवेदस्य प्रतिपादकः ग्रन्थविशेषः। स च ग्रन्थः 36 अध्यायात्मकः भरतमुनिना प्रणीतः इति परंपरा सम्मतं मतं वर्तते। स एव ग्रन्थः अस्माभिः नाट्यशास्त्रत्वेन अत्र अभिमतः। नाट्यशास्त्रस्य महावाक्यता अत्र विचारणीया। महावाक्यं नाम किम् इति विचारः तत्र करणीयः। वेदान्तेषु महावाक्यस्य विचारः भवति। महान् विचारः तत्र वेदान्तग्रन्थेषु महावाक्यम् अधिकृत्य वर्तते। तत्र अहं ब्रह्मास्मि, तत्त्वमसि इत्यादयः 4 वा क्वचित् 8 वा 12 वा अन्यथा 4 वा 12 वा 8 वा महावाक्यानि तत्र स्वीक्रियन्ते। तत्र यादृशं स्वरूपं महावाक्यस्य वर्तते, तादृशं स्वरूपम् अत्र अस्माकं शास्त्रे नैव अभिमतम्। अस्माकं शास्त्रं किं वर्तते? अस्माकं शास्त्रम् अलङ्कारशास्त्रं, नाट्यशास्त्रं, साहित्यशास्त्रं वा। तत्र विशिष्टं स्वरूपं महावाक्यस्य प्रतिपादितं। तच्च महावाक्यस्य स्वरूपं विश्वनाथेन साहित्यदर्पणे 2 परिच्छेदे प्रतिपादितं। प्रथमायामेव कारिकायां वाक्यं नाम किं, महावाक्यं नाम किम् इति विचारः विश्वनाथेन विहितः। तो पदोच्चयो वाक्यम्, आकांक्षा योग्यता सन्निधिमतां पदानां समूहो वाक्यम् इति तु ग्रन्थान्तरेषु लक्षणं विद्यते एव। विश्वनाथेन तु योग्यताकांक्षा आसक्तिः इति 3 गुणाः स्वीकृताः सन्ति। तैः गुणैः विशिष्टः यः पदोच्चयः वर्तते तत्तु वाक्यं वर्तते। महावाक्यं नाम किं? वाक्योच्चयो महावाक्यम् इति तेन लक्षणं व्यधायि महावाक्यस्य। तो अयमेव इदमेव स्वरूपम्, इदमेव वा लक्षणम् अस्माभिः स्वीक्रियते। तत्र लोचनकाराः एतत् आमनन्ति। वृत्तौ विश्वनाथस्यापि इदमेव मतं वर्तते यद् यथा योग्यताकांक्षा आसक्तिः इति 3 गुणाः वाक्ये भवन्ति, तथैव महावाक्येपि वाक्यानां योग्यता आकांक्षा आसक्तिः इति 3 गुणाः भवेयुः। अतएव योग्यता आकांक्षा आसक्ति मतां वाक्यानां यः उच्चयः समूहः वर्तते स तादृशः समूहः महावाक्यम् इति भण्येत इति लक्षणम् अस्माभिः अत्र स्वीकरणीयं वर्तते। योग्यता आकांक्षा आसक्तिः अस्माभिः प्रायशः ज्ञायन्ते, तथापि मया सरलतया बोधाय पुनरपि एतेषां स्वरूपं वक्तुं शक्यते। योग्यता पदार्थानां परस्परसम्बन्धे बाधाभावः इति विश्वनाथः कथयति। पदोच्चयस्य एतदभावेऽपि वाक्यत्वे वर्णिना सिञ्चति इत्यापि वाक्यं स्यात्। आकांक्षा प्रतीतिपर्यवसान विरहः। यतो हि प्रतीतेः पर्यवसानं न भवति, एक्सपेक्टेन्सी भवति यत् रामः इत्युक्ते किं करोति इति आकांक्षा जायते। अतएव तादृशी आकांक्षा प्रतीतिपर्यवसान विरहः भवेत् इति आकांक्षा। श्रोतुर्जिज्ञासा रूपा आकांक्षा। आसक्तिरपि बुद्धिस्था गुणः इति विश्वनाथस्य मतं वर्तते। यतो हि आसक्तिरिति पदानाम् आसक्तिः परस्पर सामीप्यं केवलम् इत्येव न, किन्तु बुद्धिस्थं गुणं वर्तते यत् बुद्धौ पदानाम् आसक्तिः प्रतीयेत, तदानीम् आसक्तिः स्यात्। तो इमे ये 3 गुणाः पदेषु भवन्ति, वाक्यगतेषु पदेषु, तयेव 3 गुणाः एते एव 3 गुणाः महावाक्येऽपि वाक्यानां यदि भवन्ति तर्हि तादृशं वाक्यानां समूहः, तादृशो वाक्यानां समूहः महावाक्यम् इति भण्येत। उदाहरणं दत्तम्। उदाहरणत्वेन 3 उदाहरणानि विश्वनाथेन अत्र महावाक्यस्य दत्तानि, यथा रामायणं, महाभारतं, रघुवंशं च इति 3 उदाहरणानि तेन दत्तानि। अभिनवकाव्यालङ्कारसूत्रे मया
महावाक्य विचारः अनया धिया विहितः वर्तते तत्र इदम् उक्तं वर्तते यद् यथा वाक्ये अर्थैकत्वं भवति एकवाक्यता भवति अन्विति भवति पदानां तथैव वाक्यानां समुच्चये वा महावाक्ये वा एकवाक्यता भवति। तो एकवाक्यतायां सत्यां वाक्यांतरेषु महावाक्यांतर्वर्तिषु वाक्येषु महावाक्यं भवति। तो समग्रः प्रबन्धः महावाक्यं भवितुमर्हति। अतो हि विश्वनाथेन उक्तमेव यद् रामायणं महावाक्यं, महाभारतं शास्त्रविशेषः वर्तते, काव्यमपि वर्तते, तदपि महाभारतमपि महावाक्यम् इति विश्वनाथः भणति, स्वीकरोति। तो प्रबन्धे यानि यानि वाक्यानि सन्ति न केवलं तेषु तेषु वाक्येषु, प्रबन्धे यानि यानि प्रकरणानि सन्ति तेष्वपि आकांक्षा योग्यता आसक्तिश्च यदि परस्परं भवति, इमे त्रयोपि गुणाः तेषु प्रकरणेषु यदा भवन्ति, यदि 36 अध्यायाः सन्ति नाट्यशास्त्रे तर्हि तेषु सर्वेषु 36 अध्यायेष्वपि आकांक्षा योग्यता आसक्तिश्च भवति, तेन नाट्यशास्त्रं महावाक्यायेत। अतएव नाट्यशास्त्रं महावाक्यं वर्तते वा न वा इति प्रश्ने विचारिते सति इदम् अस्माभिः महावाक्यस्य स्वरूपं स्वीकरणीयम्। तेन नाट्यशास्त्रस्य महावाक्यता कीदृशी वर्तते इति अस्माभिः विचिन्तयितुं शक्यते। तो एकवाक्यता अवश्यं भवेत्। एकवाक्यता का भवति? पदैकवाक्यता, वाक्यैकवाक्यता इति द्विधा एकवाक्यता प्रतिपादिता। तो वाक्यस्य विभिन्नेषु पदेषु अंगांगी भावो गुणगुणी भावो वा शेषशेषी भावो वा यदा भवति तर्हि वाक्यपदानाम् एकवाक्यता भवति। उपकार्योपकारक भावोऽपि भवितुमर्हति, विशेषण विशेष्य भावोऽपि भवितुमर्हति। एवमेव यदा महावाक्यान्तरवर्ती वाक्येषु यदा अंगांगी भावो वा गुणगुणी भावो वा शेषशेषु भावो वा उपकार्योपकारक भावो वा विशेषण विशेष्य भावो वा यदि भवति, प्रकरणेषु वा एवमेव अंगांगी भावो वा गुणगुणी भावो वा यदि भवति तर्हि समग्रः प्रबन्धः यस्मिन् एतादृशानि प्रकरणानि सन्ति, यस्मिन् एतादृशानि वाक्यानि सन्ति, स प्रबन्धः महावाक्यायेत। तो इदं विस्तरस्य अत्र समयो नास्ति। मया उदाहरणं तत्र स्वप्रबन्धे दत्तं वर्तते। यथा चतुरङ्गसैन्ये रथसैन्य, हस्तिसैन्य, अश्वसैन्य, पदातिसैन्यानि बहुविधानि सैन्यानि भवन्ति। चतुर्विधानि सैन्यानि तत्र भवन्ति। तानि सर्वाणि सैन्यानि संहत्य एकीभावं उपेत्य यः सेनापति भवति तदधीनत्वेन सर्वाण्यपि विविधानि सैन्यानि कार्यं कुर्वन्ति। एवमेव महावाक्ये यानि यानि वाक्यानि भवन्ति, वाक्योच्चयाः वा भवन्ति, प्रकरणानि वा भवन्ति, तानि सर्वाणि संहत्य एकीभावमापन्नानि भवन्ति। महावाक्यत्वं च तस्य प्रबन्धस्य ते साधयन्ति। इयं तावद् उपमा प्रदत्ता वर्तते माघेन शिशुपालवधे। श्रीकृष्णसैन्यस्य कृते श्लोकैरिव महावाक्यं व्यूहैस्तद् अभवत् बलम्। विविधैः व्यूहैः या सेना आसीत् श्रीकृष्णस्य सा तथैव एकीभूता यथा वाक्यैः वाक्यान्तरैः महावाक्यम् एकवाक्यतां धारयति। तो यथा व्यूहैः विविधैः व्यूहैः एकं बलम् एकीभावमापन्नं भवति तथैव विविधैः श्लोकैः समन्वितमपि महावाक्यम् एकवाक्यतां धारयति इति माघेनापि उक्तम्। अतएव महावाक्यस्य काव्येषु यत् स्वरूपम्, अलङ्कारशास्त्रे यत् स्वरूपं तदेव स्वरूपम् अस्माभिः अभिमतं। तस्य काचन समानतापि वर्तते वेदान्ते यन् महावाक्यं प्रतिपादितं। यतो हि एतादृशं यद् महावाक्यं भवति तत्र पुरुषार्थसिद्धिः अवश्यमेव भवेत्। यदि एकवाक्यता भवति तर्हि किञ्चित् प्रयोजनं भवति। तस्या एकवाक्यतायाः प्रयोजनं यदि भवति तर्हि पुरुषार्थसिद्धिः पुरुषार्थनिष्पत्तिः भवेत्। तो एतानि सर्वाणि महावाक्यलक्षणानि कथं निष्पद्यन्ते नाट्यशास्त्रनाम्नि ग्रन्थविशेषे इति तावदिदानीम् अस्माभिः विचारणीयम्। तत्र अनुबन्धचतुष्टयेनापि महावाक्यता ग्रन्थविशेषस्य साध्यते। यदि अनुबन्धचतुष्टयं समन्वितं भवति ग्रन्थे कस्मिंश्चित् तर्हि महावाक्यतायाः संभावना तत्र जागर्ति। पुरुषार्थनिष्पत्त्या पुरुषार्थधीर् यदि प्रादुर्भवति तर्हि तत्र महावाक्यता स्यात्। यतो हि प्रयोजनम् एकं वर्तते पुरुषार्थधीः, पुरुषार्थप्रवृत्तिः, पुरुषार्थनिष्पत्तिः। तस्य प्रयोजनस्य वशात् सर्वाण्यपि वाक्यानि सर्वाण्यपि प्रकरणानि एकीभावत्वम् आपद्यन्ते, एकवाक्यता तेषु भवति। अतएव तदानीमपि महावाक्यत्वम् अस्य प्रबन्धस्य भवेत्।
तो अस्ति नाट्यशास्त्रस्य तावत् भारतीय नाट्यपरम्परायां भारतीय नाट्यशास्त्र ग्रंथ परंपरायां महावाक्यता अस्माभिः स्वीकरणीया। यतोहि अयम् आकर ग्रन्थः वर्तते, सर्वैः आकर ग्रन्थत्वेन अयं स्वीक्रियते। नाट्यस्य सर्वाङ्गीणं समन्वितं स्वरूपम् अत्र प्रतिपादितं। नाट्यस्य प्रमाणानि अत्र प्रतिपादितानि। कैः प्रमाणैः नाट्यस्य प्रामाणिकता प्रामाण्यं स्वीक्रियेत इत्यत्र प्रतिपादितं। तो अधिकारी विषय संबंध प्रयोजनानि इति चत्वारि यानि तत्त्वानि भवन्ति अनुबन्ध चतुष्टये, तान्यप्यत्र सम्यक् प्रतिपादितानि सम्यक् निर्व्यूढानि च सन्ति। अधिकारी अत्र वर्तते विमल प्रतिभाशाली सहृदयः प्रेक्षकः, यः नाट्यस्य प्रेक्षकः अथवा यः नटः यः जिज्ञासते नाट्यं नाम कः विषयः इति, स एव अत्र अधिकारी वर्तते। तो भरतमुनिना प्रथमायामेव कारिकायाम् एतत् अनुबन्ध चतुष्टयं सूचितं वर्तते। प्रणम्य शिरसा देवौ पितामह महेश्वरौ नाट्यशास्त्रं प्रवक्ष्यामि ब्रह्मणा यदुदारतम्। तो ब्रह्मणा यदुदारतं नाट्यशास्त्रं तदहं ब्रह्मणा अधिगतं मया यन्नाट्यशास्त्रं तदहं प्रवक्ष्यामि। तो तत्र कीदृशः अधिकारी भवति, कीदृशः प्रवक्ता भवति? ब्रह्मा सदृशः प्रवक्ता, सृष्टिकर्ता ब्रह्मा इव नाट्यशास्त्रस्य प्रवक्ता भवति। शिष्यः कीदृशः भवति, अधिकारी कीदृशः भवति? भरतमुनिरिव अधिकारी भवति, येन ब्रह्मणः अधिगतं नाट्यशास्त्रं। तो एतादृशं नाट्यशास्त्रं तस्य एतादृशः अधिकारी भवति। नाट्यं तस्य प्रतिपाद्यः विषयः भवति। तो उभयो यः सम्बन्धः भवति प्रतिपाद्य प्रतिपादक भावः नाट्यवेदस्य नाट्यशास्त्रस्य च स अत्र सम्बन्धः इति विस्तरशः अभिनव गुप्तेन अभिनव भारत्यां कथम् अनुबन्धचतुष्टयम् अत्र प्रतिफलति इति प्रत्यपादि। अत्र अधिकारी निरूपणं यद् वर्तते तद् विस्तरशः अन्यत्रापि नाट्यशास्त्रे विहितं वर्तते। तो के तावदत्र अधिकारिणः भवन्ति? नाट्यस्य अनुबन्धचतुष्टयं, नाट्यशास्त्रस्य अनुबन्धचतुष्टयम्, एतत् युगपदे एव नाट्यशास्त्रे प्रतिपादितं। तो नाट्यस्यापि ये सहृदया भवन्ति, प्रेक्षकाः भवन्ति, ते अधिकारिणः भवन्ति। ते यदा अवलोकयन्ति विलोकयन्ति नाट्यं प्रयोज्यमानं, तदा तेषां बुद्धौ पुरुषार्थचतुष्टयस्य मतिर्जागर्ति, तेन नाट्यस्य प्रयोजनं प्रतिफलति। ये नाट्यशास्त्रस्य अध्येतारः सन्ति, ते नटाः सन्ति, ते यत्र अधिकारिणो भवन्ति, तेषामपि पुरुषार्थधीर्जागर्ति नाट्यशास्त्रानुशीलनेन। अतएव अनुबन्धचतुष्टयं तु नाट्यवेदस्य यथा वर्तते तथैव नाट्यशास्त्रस्यापि वर्तते। नाट्यशास्त्रस्य अधिकारिणः सामान्यजनाः अपि नाट्यवेदस्य अधिकारिणः प्रयुज्यमानस्य नाट्यवेदस्य अधिकारिणः ये प्रेक्षकाः सन्ति, ये जनाः सन्ति, ते भवितुमर्हन्ति। अतएव सर्वेषां कृते प्रयुज्यमानं नाट्यं स्वीक्रियते। ते सर्वे अधिकृताः भवन्ति, यतोहि न वेदव्यवहारोऽयं संश्राव्यः शूद्रजातिषु, तस्मात् सृजा परं वेदं पंचमं सार्ववर्णिकं। नाट्यवेदो हि नाम पंचमः सार्ववर्णिको वेदः। सर्वेषां वर्णानां कृते अयं वर्तते। सर्वेपि अत्र अधिकृताः भवन्ति नाट्यावलोकनाय इति तादृशः अत्र अधिकारः वर्णितः वर्तते। अत्र चत्वारः पुरुषार्थाः अत्र कथं प्रतिफलन्ति नाट्यवेदे इत्यपि भरतमुनिना विस्तरशः अत्र प्रतिपादितं नाट्यशास्त्रे। क्वचित् धर्मः, क्वचित् क्रीडा, क्वचित् अर्थः, क्वचित् क्षमः। धर्मार्थ काम मोक्षाणां सर्वेषाम् अत्र प्रतिपत्तिर्भवति नाट्यस्य अवलोकनेन। अतएव नाट्यं नाम यथा पुरुषार्थ प्रतिपादिकं पुरुषार्थधी प्रयोजकं भवति, तस्य अधिकारी विषय संबंध प्रयोजनानि यथा विचार्यन्ते, तथैव नाट्यशास्त्रस्यापि अधिकारी विषय संबंध प्रयोजनानि विचार्यन्ते। तेन महावाक्यता अस्य अनुबंध चतुष्टय विचारेणापि सिद्ध्यति। अनन्तरं च या अन्वितिः वर्तते नाट्यशास्त्रे, तयापि अन्वित्या नाट्यशास्त्रस्य महावाक्यता सिद्ध्यति। तो अन्वितिः अत्र कथम्, एकवाक्यता अत्र कथं वर्तते? यद् अयं ग्रन्थः संवादरूपः वर्तते। अत्र प्रश्नाः क्रियन्ते। केचन मुनयः भरतमुनिम् आगत्य प्रश्नपञ्चकम् उत्थापयन्ति। ये पञ्च प्रश्नाः तैः विहिताः, तेषां समाधानत्वेन समग्रस्य नाट्यशास्त्रस्य प्रवचनं भरतमुनिना व्यधायि इति नाट्यशास्त्रे उक्तमेव। अतएव प्रश्नपञ्चकस्य समग्रेऽपि ग्रन्थे विचारः कृतः इति कृत्वा
अत्र एकवाक्यता वर्तते। कीदृशं प्रश्नपञ्चकं? नाट्यवेदः कथं ब्रह्मन् उत्पन्नः कस्य वा कृते, कत्यङ्गः किं प्रमाणश्च प्रयोगश्चास्य कीदृशः इति नाट्यशास्त्रस्य द्वितीय तृतीय कारिकायामेव केचन आत्रेय प्रमुखाः मुनयः आगत्य भरतं प्रपच्छुः। ते प्रश्नान् कृतवन्तः, पंच प्रश्नान् ते उत्थापितवन्तः। के पंच प्रश्नाः सन्ति? यत् नाट्यवेदः कथम् उत्पन्नः इति प्रथमः प्रश्नः, कस्य कृते अयम् उत्पन्नः इति द्वितीयः, कति अंगानि अस्य सन्ति, कत्यङ्गः अयं नाट्यवेदः इति तृतीयः, चतुर्थः किं प्रमाणः, अस्य प्रमाणं किं वर्तते, पंचमश्च प्रश्नः प्रयोगश्चास्य कीदृशः, अस्य प्रयोगः कीदृशः। अत्र एतेषां पञ्चानामपि प्रश्नानां साकल्येन समाधानं भरतमुनिना समग्रेऽपि नाट्यशास्त्रे विहितम्। अतएव अस्य नाट्यशास्त्रस्य तावत् महावाक्यता सिद्ध्यति। अत्र क्रमशः प्रतिपादनं विहितं वा अथवा यथा यस्य क्रमः, यथा प्रसंगं यस्य क्रमः आयाति तत्तत् प्रकरणं स्वीकृत्य अत्र पञ्चानामपि प्रश्नानां साकल्येन विचारः कृतः इति प्रश्नः उदेति। तो केचन आचार्याः अत्र दोषम् आरोपयन्ति नाट्यशास्त्रे यदत्र क्रमस्य निर्वाहः न कृतः। येन क्रमेण मुनिभिः प्रश्नाः उत्थापिताः तेनैव क्रमेण प्रश्नानां समाधानं करणीयमासीत्, किन्तु अत्र आचार्यस्य अभिनवगुप्तस्य इदं समाधानं वर्तते यत् अत्र क्रमनिर्वाहस्य आवश्यकता नोदेति, यतोहि एते सर्वेपि प्रश्नाः परस्परं सम्बद्धाः सन्ति। तो एकस्य प्रश्नस्य विचारे कृते अन्ये प्रश्नाः स्वयमेव तत्र क्वचित् परापतन्ति। अतएव पृथक् पृथक् एकैकं कृत्वा एतेषां पञ्चप्रश्नानां विचारः कर्तुं न शक्यते। प्रथमा यः प्रश्नः वर्तते तस्य विचारः आरब्धः, किन्तु अन्येपि ये प्रश्नाः ते तत्र सम्बन्धिताः भवन्ति। तो इति क्रमस्य तथा निर्वाहः अत्र अस्मिन् शास्त्रे नैव अपेक्षते इति नात्र क्रमं प्रति भरः अस्माकम् इति अभिनवगुप्तः अत्र सूचयति। क्रमनिर्वाहस्य तादृशी अत्र अपेक्षा नैव जागर्ति, यतोहि यदि तादृशः क्रमनिर्वाहः अत्र क्रियेत तर्हि व्यवस्था छिद्येत, महावाक्यता नैव सिद्ध्येत। यतोहि यादृशः यथा प्रसङ्गः यथा आगच्छति तथा निरूपणं करणीयं भवति। किन्तु एतेषां पञ्चानामपि समाधानं, पञ्चानामपि प्रश्नानां समाधानं नाट्यशास्त्रे भरतमुनिना विहितम्। अतएव महावाक्यता भवति। प्रथमः यः प्रश्नः वर्तते नाट्यवेदः कथम् उत्पन्नः, तस्य समाधानं तेन प्रथमे एव अध्याये विहितं। यदा त्रेतायुगः समायातः लोकाः सुखिता दुःखिता अभवन्, कृतयुगस्य कालः अतीतः, तो देवाः चिन्तितवन्तः यद् इदानीं लोकाः दुःखिताः सन्ति, ये चत्वारो वेदाः सन्ति ते स्त्रीणां कृते शूद्राणां कृते उपादेयाः न सन्ति, अतएव पञ्चमस्य वेदस्य इदानीं सृष्टिः करणीया ब्रह्मणा इति ते ब्रह्माणं कृत्वा प्रार्थितवन्तः। तस्मात् सृजा परं वेदं पञ्चमं सार्ववर्णिकम् इति देवैः प्रार्थितः ब्रह्मा पञ्चमं नाट्यवेदं ससर्ज। तो नाट्यवेदस्य उत्पत्तिः एवं जाता। तस्य प्रयोगः, प्रथमः प्रयोगः कथं भरतमुनिना ब्रह्मणा उपदिष्टेन भरतमुनिना विहितः इत्यपि अत्र प्रथमे अध्याये वर्णितः। तत्र विघ्नाः आगताः इत्यपि सर्वं वर्णितं। तो प्रथमः यः प्रश्नः कथम् उत्पन्नः इति तस्य समाधानं कुरुता भरतमुनिना न केवलं कथम् उत्पन्नः इति समाधानं कृतं, किन्तु तस्य प्रयोगः कथं, प्रथमः प्रयोगः कथम् अभवत्, तत्र विघ्नाः कथम् अभूवन्, कथं विघ्नानां निवारणाय कास्का व्यवस्था कृता, कथं नाट्यमण्डपस्य निर्माणस्य आवश्यकता जजागार, नाट्यमण्डपः निर्मितः विश्वकर्मणा इति सर्वं प्रतिपादितं। तो एकस्य प्रश्नस्य समाधानक्रमे अन्येपि बहवः विषयाः ये यथा अवसरं तत्र यथा प्रसङ्गं ते परापतन्ति, तेषां तथैव समाधानं भरतमुनिना अत्र विहितं। तो अनन्तरं च प्रसङ्गः आगतः यत् नाट्यमण्डपः निर्मितः। तो मुनयः पुनः प्रश्नं कृतवन्तः यत् नाट्यमण्डपस्य निर्माणं कथं भवति इति व्याख्येयम् इदानीं। तो द्वितीये अध्याये नाट्यमण्डपः कीदृशः निर्मीयते, कथं निर्मीयते इति विषयः तेन गृहीतः। तो यादृशः क्रमः अन्येषु शास्त्रेषु कदाचित् निर्वोढुं शक्यते, तादृशः क्रमः अत्र न अपेक्षितः। यतोहि यथा प्रसङ्गं सर्वेपि नाना विषयाः, यतोहि नाट्यं नाम नाना शास्त्राणां, नाना कलानां, नाना ज्ञानानां, विज्ञानानां च तत्र समुच्चयो भवति, तत्र बहवः विषयाः प्रतिपाद्याः भवन्ति। तो एके प्रश्ने विचारिते सति नाना विषयाः तत्र प्रसङ्गतया प्रासङ्गिकतया समायान्ति।
अतएव तेषां सर्वेषां विषयाणां युगपदेव विचारः भरतमुनिना कृतः, येन सर्वाङ्गीणं विवेचनं भवेत्। एतादृशं सर्वाङ्गीणं विवेचनं नाट्यशास्त्रे विहितं, तेनैव अस्य महावाक्यता अत्र अस्माभिः स्वीकर्तुं शक्यते। तो द्वितीय अध्याये अतएव नाट्यमण्डपस्य विचारः कृतः। कस्य कृते अयं नाट्यवेदः उत्पन्नः इति द्वितीयः प्रश्नः तेषां मुनीनाम् आसीत्। तस्य उत्तरं प्रथमे अध्याये एव भरतमुनिः प्रददाति। दुःखार्तानां शमार्तानां शोकार्तानां तपस्विनां विश्रान्तिजननं काले नाट्यमेतद् भविष्यति। ये दुःखार्ताः सन्ति जनाः, ये शोकार्ताः सन्ति, ये जनाः अत्यन्तमेव पीडिताः सन्ति, ये पददलिताः सन्ति जनाः, येषाम् आश्वासनं किमपि नास्ति, तेषां कृते आश्वासनदायकम् इदं नाट्यं भवति। भिन्नरुचीनां जनानां समाधानम् एकं भवति। नाट्यं भिन्नरुचेर्जनस्य बहुधाप्येकं समाराधनं। तो जनानां चित्तरञ्जनाय, समाधानाय, विश्रान्तिदानाय चित्तस्य या विश्रान्तिर्भवति, परमविश्रान्ति नाट्यस्य अवलोकनेन अनुभूयते। एतादृशम् अस्य प्रयोजनं वर्तते नाट्यवेदस्य। तो कस्य कृते अयम् उत्पन्नः? तेषां सर्वेषां जनानां, ये दुःखपीडिताः जनाः सन्ति, ये विश्रान्तिम् अपेक्षन्ते, ये श्रमिकाः सन्ति, ये गृहिण्यो वा भवेयुः, बालकाः वा भवेयुः, सामान्याः जनाः यो भवेयुः, केवलं राजानः, उच्चवर्गीयाः जनाः, तेषामेव कृते इदं नाट्यं न वर्तते। केवलं विप्राः विद्वांसः स्युः, तेषामेव कृते इदं न वर्तते, अपि तु सर्वेषां जनानां कृते अयं नाट्यवेदः वर्तते इति। कस्य कृते अयम् उत्पन्नः? सर्वेषां कृते अयम् उत्पन्नः, जनानां कृते अयम् उत्पन्नः। साधारणजनानां कृते अपि वर्तते, विशिष्टजनानामपि कृते वर्तते। तो एतद् विस्तरशः भरतमुनिना एतत् प्रत्यपादि। कस्य कृते? अन्यत्रापि विचारः, अधिकारी विचारः, कि अत्र अवलोकयितारः भवेयुः, कीदृशी तेषां प्रवृत्तिः इति सिद्ध्यध्याये 27तमे विस्तरशः विचारः विहितः वर्तते। तृतीयः यः प्रश्नः वर्तते प्रश्नपञ्चके, सः प्रश्नः नाट्यवेदः कत्यङ्गः। तो कति अङ्गानि अस्य नाट्यवेदस्य सन्ति? तो क्वचित् तु अभिनयत्रयं गीतातोद्यं चेति पञ्चाङ्गं नाट्यम् इति एकं मतं वर्तते। त्रय अभिनयाः सन्ति, आंगिकं, वाचिकं, सात्विकं चेति गीतम् आतोद्यम् इति पञ्चाङ्गात्मकं नाट्यं भवति इति एकं मतं। भरतमुनिना 6 अध्याये 10कारिकायां रसाभावाय अभिनयः, धर्मी, वृत्तिप्रवृत्तयः, सिद्धि, स्वरास्तथा तोद्यं, गानं, रङ्गश्च संग्रहः इति 11 तत्त्वानां 11 कोटीनां संग्रहः प्रतिपादितः। तो ते सर्वेपि पदार्थाः, ताः सर्वाः अपि कोटयः नाट्यस्य अङ्गभूताः भवन्ति। रसाभावा, अभिनयः, धर्मी, वृत्तिः, प्रवृत्ति, सिद्धि, स्वराः, आतोद्यं नाम नाट्यस्य वाद्ययन्त्राणि यानि भवन्ति, गानं, सङ्गीतं वा, गीतिर्वा, रङ्गः, नाट्यमण्डपः, रङ्गमञ्चः इति 11 तत्त्वानि सन्ति। तो तानि अस्य नाट्यवेदस्य अङ्गानि भवन्ति। तो कत्यङ्गः नाट्यवेदः इति प्रश्नस्य समाधाने 11 तत्त्वानि अनेन प्रतिपादितानि। एतेषाम् 11 तत्त्वानां कीदृशः क्रमः, कीदृशः परस्परसम्बन्धः नाट्यवेदस्य प्रयोगे भवति इति यथा भरतमुनिना प्रतिपादितं, तेन नाट्यशास्त्रस्यापि महावाक्यता भवति, प्रयुज्यमानस्य नाट्यस्यापि महावाक्यता भवति। तो तादृश अन्तःसम्बन्धः यदि रसभाव, वृत्ति, प्रवृत्ति, धर्मी इत्यादि तत्वेषु रक्ष्यते, तर्हि नाट्यस्यापि महावाक्यता जायते। तो तादृशस्य सम्बन्धस्य, अन्तःसम्बन्धस्य प्रतिपादने नाट्यशास्त्रस्यापि महावाक्यता जायते। तो अत्र याः नानाकोटयः सन्ति, यानि अङ्गानि सन्ति नाट्यस्य, तानि कथं परस्पर सम्बद्धानि, तो तेषु परस्परम् अनुस्यूतेषु कथं एकवाक्यता भवति प्रयुज्यमाने नाट्ये इति प्रतिपादनं भरतमुनिना यथा विहितं, तत् कथं विहितं यद् एतत्तु परस्ताद् वयं विचारयामः। 4 अभिनयाः सन्ति, 4 वृत्तयः सन्ति, 4 प्रवृत्तयः सन्ति इति सर्वेपि विषयाः नाट्यशास्त्रस्य 36 अध्यायेषु गृहीताः सन्ति। रसाः
रसनिरूपणं कृतं षष्ठे अध्याये, भावनिरूपणं कृतं सप्तमे अध्याये, अभिनयाः निरूपिताः अष्टमाद् अध्यायात् पञ्चविंशतितमम् अध्यायं यावत् अत्यन्तं विस्तरेण सर्वेपि अभिनयाः अत्र निरूपिताः सन्ति। आङ्गिकं वाचिकं सात्विकम् आहार्यम् इति सर्वम् अत्र अभिनयजातं भरतमुनिना एतेषु अष्टादशसु अध्यायेषु निरूपितं। धर्मी भवति द्विविधा, नाट्यधर्मी लोकधर्मी च इति द्विविधा शैली भवति नाट्यप्रयोगस्य, तस्याः विवेचनं कृतं त्रयोदशे अध्याये। प्रत्ययः प्रवृत्तयः निरूपिताः त्रयोदशे अध्याये, वृत्तीनां समुत्थानं निरूपितं विंशतमे अध्याये, सिद्धिः निरूपिता सप्तविंशतितमे अध्याये, स्वराः आतोद्यं चैत्यादिकं सर्वोऽपि गान्धर्ववेदः निरूपितः तेन अष्टाविंशतितमात् आरभ्य चतुर्विंशतितमम् अध्यायं यावत्। सप्तसु अध्यायेषु संगीतस्य सर्वेपि विषयाः अत्र प्रतिपादिताः सन्ति। रङ्गः नाट्यमण्डपो वा द्वितीये अध्याये निरूपितः इति समग्रेऽपि नाट्यशास्त्रे रसाभावा अभिनया धर्मी वृत्ति प्रवृत्तयः सिद्धि स्वरः आतोद्यम गानं रङ्गः इति एकादश विषयाः द्वितीयाध्यायात् षट्त्रिंशत्तमम् अध्यायं यावत् एते सर्वेपि विषयाः एतानि सर्वाण्यपि अङ्गानि साकल्येन प्रतिपादितानि इति कृत्वा महावाक्यता पुनः सिद्ध्यति। अस्य नाट्यस्य केचन उपविषयाः एतदन्तर्गताः भवन्ति, तेषामपि प्रतिपादनं भरतमुनिना यथावसरं विहितं। यथा हि पूर्वरङ्गं भवति, नाट्यप्रयोगात् प्राक् पूर्वरङ्गः प्रयोजनीयः, तस्य प्रतिपादनं विहितं पञ्चमे अध्याये। गतिर्भवति, चार्यो भवन्ति, अङ्गहारा भवन्ति, कर्णा भवन्ति, तेषां प्रतिपादनं चतुर्थे अध्याये विहितः। गतीनां प्रचारः आसनविधानं द्वादशे अध्याये निरूपितं वर्तते। तो एवं तृतीयः यः प्रश्नः वर्तते कत्यङ्गः इति, तस्य प्रश्नस्य तु समाधानं समग्रेपि नाट्यशास्त्रे अनुस्यूतं वर्तते। यतो हि यानि एकादश तत्त्वानि सन्ति तानि विस्तरशः द्वितीयात् अध्यायात् अन्तिमम् अध्यायं यावत् भरतमुनिना प्रतिपादितानि। चतुर्थः यः प्रश्नः वर्तते नाट्यवेदः किं प्रमाणः, अस्य नाट्यवेदस्य प्रमाणं किं। यथा अस्य नाट्यवेदस्य कृते नाट्यशास्त्रस्य कृते महावाक्यस्य स्वरूपं किञ्चित् विशिष्टं भवति, तथैव नाट्यशास्त्रे प्रमाणस्य स्वरूपमपि किञ्चित् विशिष्टं भवति। दर्शनेषु तावत् प्रत्यक्षम् अनुमानम् उपमितिः आगमः इति चत्वारि प्रमाणानि क्वचित् पञ्च षट् वा प्रमाणानि स्वीक्रियन्ते। अत्र भरतमुनिना लोको वेदस्तथाध्यात्मं प्रमाणं त्रिविधं स्मृतम् इति त्रीणि प्रमाणानि अत्र नाट्यशास्त्रस्य कृते नाट्यवेदस्य कृते स्वीकृतानि सन्ति। तो लोकः यः दृश्यमानं यत् जगत् वर्तते, अथवा आदिभौतिकम् आदिदेविकम् आध्यात्मिकम् इति त्रैविध्येन ज्ञायमानः यः लोकः वर्तते, सः लोकः एकं प्रमाणम् अत्र वर्तते। यतो हि यत्किमपि नाट्ये प्रस्तूयते, नाट्यशास्त्रे च यद् वर्ण्यते स तु लोकादेव गृह्यते। लोकः यदि वर्तते तर्हि नाट्यं वर्तते, लोकः यदि वर्तते तर्हि नाट्यशास्त्रस्यापि तत्र प्रतिपादनं कर्तुं शक्यते। अत एव लोकस्तु आधारभूतः, लोकः एव आधारभूतत्वेन प्रमाणस्य निकषोपलः अत्र भवति। द्वितीयं प्रमाणम् अत्र वेदः। वेदो हि नाम अत्र यत् शास्त्रं वर्तते तस्य तत् अपरं प्रमाणं द्वितीयं प्रमाणं वर्तते। तृतीयं प्रमाणम् अध्यात्मम्। अध्यात्मं नाम किं, यत् नटस्य यत् चैतन्यं, निर्मलं यत् चैतन्यं, तस्य समाधौ या स्थितिर्भवति निर्मलचैतन्यस्य, तद् तृतीयं प्रमाणं भवति। तो लोको वेदस्तथा अध्यात्मं प्रमाणं त्रिविधं स्मृतम् इति प्रमाणस्य निरूपणम् अत्र विस्तरेण पञ्चविंशतितमे अध्याये विहितं। कथं लोक एव आधारभूतः वर्तते इत्यपि तत्र प्रत्यपादि। लोकसिद्धं भवेत् सिद्धं नाट्यं लोकात्मकं तथा। लोकसिद्धमेव अत्र वस्तु ग्राह्यं भवति, नाट्यं लोकात्मकं भवति। शास्त्रेण सर्वमपि अत्र निर्णेतुं न शक्यते। अतएव यत् शास्त्रेण निर्णेतुं न शक्यते तस्य निर्णयः लोकेन कर्तुं शक्यते इत्यपि तत्र भरतमुनिना कथितं। तो न च शक्यं हि लोकस्य स्थावरस्य चरस्य च शास्त्रेण निर्णयः कर्तुं भावचेष्टा विधिं प्रति। तो ये भावाः यायाश्च चेष्टाः अत्र अभिनीयन्ते प्रस्तूयन्ते, तासां तेषां भावानां चेष्टानां वा
साकल्येन निर्णयः केवलम् एकेन ग्रन्थेन एकेन शास्त्रेण कर्तुं न शक्यते, यतोहि लोकस्तु महान् वर्तते। तो तस्मिन् नानाविधाः चेष्टाः नानाविधाः भावाः सन्ति, तस्मात् लोकात् ते भावाः चेष्टाश्च साकल्येन ज्ञेतुं शक्यन्ते, अतएव लोकोऽप्यत्र प्रमाणम्। तस्मात् लोकप्रमाणं हि विज्ञेयं नाट्ययोक्तृभिः, अतएव लोकप्रमाणम् इदं प्रथमतया अत्र ग्राह्यम्। पञ्चमः यः प्रश्नः वर्तते, प्रयोगश्चास्य कीदृशः। अस्य प्रश्नस्य समाधानं यद्यपि समग्रेपि नाट्यशास्त्रे अनुस्यूतं वर्तते, यतोहि अभिनयः कथं भवति, चतुर्विधः अभिनयः, आङ्गिकं कीदृशं भवति, तत्र 64 हस्ताः भवन्ति, 36 दृष्टयः भवन्ति, 13 विधं शिरः भवति इति सर्वम् अभिनयजातं यत् प्रतिपादितं, तस्मिन् प्रतिपादने एव प्रयोगः कथं भवति। अभिनय यदा यदा भवति तदा तदैव नाट्यस्य प्रयोगो भवति। अतएव समग्रस्य अभिनयस्य निरूपणं वर्तते। अष्टमादध्यायात् 25तमम् अध्यायं यावत् तत्रापि नाट्यस्य प्रयोगः कीदृशः भवति इति प्रश्नस्य समाधानं तत्र वर्तते एव, किन्तु विशेषेण अत्र समाधानम् अन्यत्र भरतमुनिना विहितं वर्तते। तो कीदृशः प्रयोगः भवति, कति विधः प्रयोगः भवति नाट्यस्य। प्रयोगो द्विविधश्चैव, विज्ञेयो नाटकाश्रयः। द्विविधः प्रयोगः भवति नाट्यस्य, सुकुमारस्तथा वित्तः। सुकुमारप्रयोगः आविद्धश्च प्रयोगः इति द्विविधः प्रयोगः भवति। सुकुमारः लालित्य सम्पन्नः प्रयोगः, कैशिकी वृत्ति विशिष्य यत्र भवति तादृशः लयात्मकः मार्दवगुणसम्पन्नः मृदुप्रयोगः भवति सुकुमारप्रयोगः। यः रौद्ररसेन सम्मिश्रितः प्रयोगः भवति, यत्र तत्र उद्धताः गतयः भवन्ति, तादृशः प्रयोगः आविद्धप्रयोगः भवन्ति। तो यानि 10 रूपकाणि भवन्ति तेषु केषाञ्चित् रूपकाणां प्रयोगः सुकुमारप्रयोगः स्यात्, अपरेषां च अन्येषां रूपकाणां प्रयोगः आविद्धप्रयोगः स्यात्। तो नाटकं सप्रकरणं भाणो वीथ्यङ्क एव च सुकुमारप्रयोगाणि। एतानि रूपकाणि नाटकं प्रकरणं भाण वीथि अङ्कः इति 5 यानि रूपकाणि सन्ति, तेषां प्रयोगः सुकुमारप्रयोगो भवति। तत्र उद्धताः गतयो न भवन्ति, तत्र रौद्ररसस्य प्राधान्यं न स्यात्, तत्र शृङ्गारः भवेत्, शृङ्गारो वा रसो भवेत्, वीररसोऽपि भवितुमर्हति, किन्तु लालित्येन सम्पन्नो भवति। तत्र वीरललितो नायकः स्यात्, धीरोदात्तो वा नायकः स्यात्, धीरोद्धतो नायकः तथा न स्यात् इति 5 रूपकाणि तु सुकुमारप्रयोगार्हाणि भवन्ति। अन्यानि यानि रूपकाणि सन्ति, डिमः समवकारश्च, व्यायोगीः मृगौ तथा, एतानि 4 यानि रूपकाणि सन्ति तानि आविद्धप्रयोगार्हाणि सन्ति। तो एतानि अत्र असुराः भवन्ति पात्रत्वेन, देवाः भवन्ति, अत्र उद्धतानि पात्राणि भवन्ति, एतेषु रूपकेषु डिमे वा समवकारे वा व्यायोगे वा। तो एतेषां रूपकाणां प्रयोगः आविद्धप्रयोगः भवेत्, उद्धतप्रयोगः भवेत् इति द्विविधः प्रयोगः। इति प्रयोगः कीदृशः इति यः प्रश्नः, पञ्चमः प्रश्नः, तस्य इदमपि समाधानं भवितुमर्हति। तो एवं नाट्यशास्त्रस्य समग्रेऽपि ग्रन्थे ये 5 प्रश्नाः मुनिभिः विहिताः, तेषां समाधानं यथावसरं यथा प्रसङ्गं विहितम् इति महावाक्यता अस्य भवति। नाट्यशास्त्रस्य यः प्रश्नः नाट्यविषये तृतीयः प्रश्नः कृतः, कत्यङ्गः इति, तत्र तस्य प्रश्नस्य समाधानावसरे 11 यानि अङ्गानि प्रतिपादितानि, तानि समग्रेऽपि नाट्यशास्त्रे प्रतिपादितानि। तेनापि अत्र एकवाक्यता नाट्यशास्त्रस्य भवति, महावाक्यता अत्र भवति, तेन समग्रेऽपि ग्रन्थे अन्वितिः वर्तते इति कृत्वा नाट्यशास्त्रस्य महावाक्यत्वं सिद्ध्यति। अन्यत्र अस्माभिः यदुक्तं यत् 11 यानि तत्त्वानि सन्ति, रसाभावः अभिनयः धर्मी वृत्ति प्रवृत्तयः सिद्धिस्वरास्तथा तोद्यं गानं रङ्गः इति यानि 11 तत्त्वानि सन्ति, तेषु परस्परं श्रृङ्खलाबद्धतया कश्चन सम्बन्धः वर्तते। तो रसान् विना भावाः न भवन्ति, भावान् यदि रसाः न स्युः, भावाः न स्युः, तर्हि अभिनयाः अपि न स्युः। रसा भावाः अभिनयाः यदि न स्युः तर्हि धर्मी न प्रादुर्भूयेत। रसा भावाः अभिनयाः धर्मी इति एते न सन्ति,
तर्हि वृत्तयः प्रवृत्तयोऽपि न स्युः इति परस्परम् एतेषाम् अत्यन्तमेव समवाय सम्बन्धः वर्तते। एते सर्वे समवेता भवन्ति, एकं विना अत्र अपरं न तिष्ठति इति एतादृशः सम्बन्धः भवति। कथं परस्परम् एतेषाम् अनुस्यूतत्वं भवति इति अलातचक्रन्यायेन एते आयान्ति गच्छन्ति च पृथक् पृथक् एतेषाम् अत्र प्रतीतिः नाट्ये प्रयुज्यमाने न भवति। यद् एते रसाः अस्माभिः अनुभूयन्ते, एते भावाः सन्ति, इयम् एतादृशी वृत्तिर्वर्तते, इयम् एतादृशी प्रवृत्तिर्वर्तते इति नाट्यस्य अनुभूतिकाले इति पृथक् पृथक् एतेषां तत्त्वानाम् अत्र अनुभूति न भवति, किन्तु एतेषां तादृश अलातचक्रन्यायेन सम्मिश्रणं भवति, परस्परम् अनुस्यूतत्वम् एतेषां भवति, यद् एकं विना अपरम् अत्र न तिष्ठति इति सम्बन्धः अत्र प्रतिपादितः। तत्र क्वचित् संख्यादृष्ट्यापि सम्बन्धः एतेषां भरतमुनिना प्रतिपादिताः। ते च सम्बन्धाः इत्थं सन्ति यत् चत्वारो मूलरसाः सन्ति। तत्र अष्टौ रसाः प्रतिपादिताः, शान्तश्च नवमो रसः इत्यपि प्रतिपादितं, किन्तु ये अष्टौ रसाः सन्ति तेषु चत्वारो रसाः मूलरसाः सन्ति इति भरतमुनिना उक्तं। तो चत्वारो हि तत्र मूलरसाः, शृङ्गारः, वीरः, रौद्रः, अद्भुतश्च इति चत्वारो तत्र मूलरसाः सन्ति। तैः अन्ये अवान्तररसाः जायन्ते, अद्भुतो न भवति, बीभत्सो रसो भवति मूलरसेषु। तो शृङ्गारः, वीरः, रौद्रः, बीभत्सश्च इति चत्वारो मूलरसाः भवन्ति। एतेभ्यः चतुर्भ्यः मूलरसेभ्यः चत्वारः अवान्तररसाः जायन्ते। शृङ्गारात् जायते हास्यः, वीराच्च अद्भुतो रसः, रौद्रात् करुणो रसः, बीभत्साच्च भयानकः इति भरतमुनिना उक्तं। तो इति अन्तःसम्बन्धः कश्चन रसेषु परस्परं भरतमुनिना प्रतिपादितं। तो अयम् अन्तःसम्बन्धः अवश्यमेव मन्तव्यः, यतोहि पुरुषार्थपरत्वम् एतेषां रसानां भवति। यदि पुरुषार्थधीर् न भवति, पुरुषार्थप्रवृत्तिर्न भवति, तर्हि रसोऽपि तत्र न स्यात्। अतएव मनोरञ्जने, चित्तरञ्जने, रसास्वादे च अयमेव भेदः भवति। अस्माभिः चलचित्रं विलोक्यते, तत्र अस्माकं चित्तरञ्जनं जायते, किन्तु पुरुषार्थधीः भवति वा न वा इति तत्र आवश्यकं नास्ति, अस्माकं मनोरञ्जनं भवति। किन्तु नाट्यस्य यानि यानि अङ्गानि सन्ति तेषां यदा प्रयोगः भवति सर्वेषां, तदा पुरुषार्थधीः अवश्यमेव भवेत्। तो पुरुषार्थ प्रतिपादकत्वेन एतेषां परस्परम् अन्तःसम्बन्धः भवति। तो शृङ्गारः कामपुरुषार्थेन सम्बद्धः वर्तते, वीरो धर्मपुरुषार्थेन सम्बद्धो वर्तते, रौद्रो रसः अर्थपुरुषार्थेन सम्बद्धो वर्तते, बीभत्सश्च रसः मोक्षपुरुषार्थेन सम्बद्धो वर्तते। कथम् एतेषाम् एकैकशः चतुर्भ्यः पुरुषार्थेभ्यः अनिवार्यः सम्बन्धः वर्तते, समवाय सम्बन्धः एतेषां चतुर्भ्यः पुरुषार्थेभ्यः वर्तते। यदि शृङ्गारो रसः वर्तते तर्हि कामपुरुषार्थस्य निष्पत्तिः कामपुरुषार्थधीः अवश्यमेव भवेत्। यदि वीररसो वर्तते तर्हि धर्मपुरुषार्थधीः अवश्यमेव तत्र भवेत् इति तत्र तर्कसङ्गत प्रणाल्या भरतमुनिना अभिनवगुप्तेन च तत्र साधितम्। अतएव यदि चत्वारो मूलरसाः सन्ति तर्हि चतुर्भ्यः मूलरसेभ्यः एते चत्वारः पुरुषार्थाः निष्पद्यन्ते। अतएव चत्वारः एव मूलरसाः मन्तव्याः, यतोहि पुरुषार्थास्तु चत्वारः एव सन्ति। तेभ्यः चतुर्भ्यः मूलरसेभ्यः हास्यम्, अद्भुतः, करुणः, भयानकः इति चत्वारः अवान्तररसाः निष्पद्यन्ते। एतेषां चतुर्णां मूलरसानाम् अवान्तररसानां च क्रमशः सम्बन्धः आहार्य, वाचिक, आंगिक, सात्विकैः अभिनयैः भवति। शृङ्गाररसस्य विशिष्टः सम्बन्धः आहार्येण अभिनयेन भवति। तत्र सज्जा क्रियते, शृङ्गारः विधीयते, तो शृङ्गाररसस्य सम्बन्धः विशिष्य आहार्येण अभिनयेन वर्तते। वीररसस्य धर्मपुरुषार्थेन यथा सम्बन्धः, तथैव वाचिकेन अभिनयेन सम्बन्धः अस्य रसस्य वर्तते। यतोहि धर्मप्रतिपादनं वाचा विधीयते। तो यत्र यत्र वीरो रसः समुल्लसति तत्र वाचिकाभिनयस्य विशिष्य प्राधान्यं भवति। यथा मुद्रा राक्षसे वीरो रसः वर्तते, तत्र वाचिकाभिनयः अङ्गीभूतः भवति।
रौद्ररसः यत्र वर्तते तत्र अर्थपुरुषार्थः, यतोहि यत्र उद्धताः गतयो भवन्ति, विशिष्य शारीरिकचेष्टाः भवन्ति रौद्ररसस्य समुल्लासे, तत्र अर्थपुरुषार्थस्य यद् याः सांसारिक्याः प्रवृत्तयः भवन्ति, समग्रस्य संसारस्यापि यत् येषु लाभः भवति, यासु लाभः भवति, तादृश्यः प्रवृत्तयः रौद्ररसे प्रयुज्यमाने स्युः। अतएव अर्थपुरुषार्थेन रौद्ररसस्य सम्बन्धः विशेषः वर्तते। यदा रौद्रः भवति तर्हि अवान्तररसत्वेन करुणो रसः भवेत्, यतोहि तत्र शोकः स्यात्, रौद्ररसे प्रयुज्यमाने अपरेषां तत्र काचन हानिः स्यात्। अतएव अवान्तररसत्वेन तत्र करुणो रसः स्यात्। विभत्से रसे जुगुप्सा जायते, जुगुप्सा तत्र स्थायी भावः, तत्र संसारात् जुगुप्सा जायते, विरक्तिः जायते। अतः विभत्से प्रयुज्यमाने वैराग्य भावः उदीयेत, वैराग्य भावे उदयमाने मोक्षप्रवृत्तिः मोक्षधीर् जायेत इति कृत्वा विभत्सस्य तत्र शुद्धः उद्वेगी चेति द्विधा वीररसः तत्र भरतमुनिना अभिनवगुप्तेन च प्रत्यपादि। तो शुद्धस्य विभत्सरसस्य तत्र मोक्षधीः अवश्यमेव भवेत् विभत्सरसे तस्मिन् प्रयुज्यमाने इति तत्र विस्तरशः प्रतिपादितम्। अतएव विभत्सस्य मोक्षपुरुषार्थेन सम्बन्धः भयानकः तस्य अवान्तररसः वर्तते। एतेषां चतुर्णामपि रसानां चतुर्विधैः अभिनयैः सह क्रमशः सम्बन्धः वर्तते। आहार्यवाचिक आंगिक सात्विकैः एतेषां च चतुर्णाम् अभिनयानां कैशिकी भारती आर्भटी सात्वती इति चतुस्रिभ्यः वृत्तिभ्यः सम्बन्धः भवति। क्रमशः आहार्यस्य कैशिकी वृत्त्या भवति सम्बन्धः, वाचिकस्य भारती वृत्त्या सम्बन्धो भवति, आंगिकस्य आर्भटी वृत्त्या सम्बन्धो भवति। यतोहि तत्र उद्धताः गतयः भवन्ति आर्भट्यां वृत्त्यां, सात्विकस्य सात्वती वृत्त्या संबंधो भवति। तथम एवं एतेषाम् एकादश तत्वानां यथा यथा चतुर्धा विभागः विहितः येषां तेषां क्रमशः चतस्रिभ्यः अन्तःसम्बन्धः कथं भवति इति यत्र नाट्यशास्त्रे प्रतिपादितं। तो चतुर्विधा पुरुषार्थाः तेषां क्रमशः सम्बन्धः चतुर्विधेभ्यः मूलरसेभ्यः, एतेषां चतुर्विधानां मूलरसानां सम्बन्धः चतुर्भ्यः अवान्तररसेभ्यः, एतेषां चतुर्णां मूलरसानाम् अवान्तररसानां च सम्बन्धः चतुर्विधेभ्यः क्रमशः चतुर्विधेभ्यः अभिनयेभ्यः, एतेषां चतुर्विधानाम् अन्तःसम्बन्धः क्रमशः चतस्रिभ्यः वृत्तिभ्यः, एतासां चतस्रीणां च वृत्तीनां क्रमशः तथैव सम्बन्धः चतस्रिभ्यः प्रवृत्तिभ्यः। दाक्षिणात्या अवन्ती मागधी पाञ्चाली इति याश्चतस्रः वृत्तयः प्रतिपादिताः, तासां सम्बन्धः एतैः चतुस्रिभिः तथैव क्रमेण घटेत इति एतादृशी व्यवस्था अत्र वर्तते। इयम् अस्माभिः शास्त्रधिया ज्ञातुं शक्यते, जटिला व्यवस्था वर्तते, किन्तु यदा नटः यदा प्रयुनक्ति तदा एतादृशा अन्तःसम्बन्धाः स्वतः एव तत्र स्थाप्यन्ते। अत्र तत्र तर्कसङ्गतः एतादृशः सम्बन्धः भवति। तथैव चतुर्विधाः नायकाः भवन्ति, धीरललितः, धीरोदात्तः, धीरोद्धतः, धीरशान्तः। एतेषामपि चतुर्विधानां नायकानां तथैव चतुर्विधैः रसैः क्रमशः सम्बन्धो घटेत। धीरललितस्य शृङ्गारेण रसेण सम्बन्धः, तेन कामपुरुषार्थेन सम्बन्धः, हास्यं तत्र हास्यरसस्तत्र अवान्तररसः स्यात्, आहार्य अभिनयः तत्र विशिष्य स्यात्, कैशिकी वृत्ति तत्र विशिष्य स्यात्। धीरोदात्तः यः नायकः वर्तते तस्य सम्बन्धः वीररसेण वर्तते, यत्र यत्र वीरोरसः तत्र तत्र धीरोदात्तः नायकः स्यात्, धर्मपुरुषार्थेन तस्य सम्बन्धः भवति। भारती वृत्ति विशिष्य तत्र स्यात्, वाचिक अभिनयः तत्र विशिष्य स्यात्। एवमेव धीरोद्धतो यः नायकः वर्तते तस्य रौद्रेण रसेण विशिष्य सम्बन्धः, आंगिकं तत्र विशिष्य भवेत्, तस्य अभिनये आंगिकाभिनयः विशिष्य उपादीयेत। आर्भटी वृत्तिः तत्र यत्र उद्धताः गतयः भवन्ति तादृशी आर्भटी वृत्तिः विशिष्य भवेत् इति एतादृशः सम्बन्धः धीरोद्धत नायकस्य आर्भट्या वृत्त्या आंगिकाभिनयेन करुणरसेन रौद्ररसेन मूलरसेण अर्थपुरुषार्थेन च भवति। पाञ्चाली वृत्तिर्भवति, सात्वती वृत्तिर्भवति, तस्या सात्विकेन अभिनयेन विभत्सेन रसेण मोक्षपुरुषार्थेन च विशिष्य सम्बन्धो घटेत। एवं चत्वारः भेदाः कृताः।
तेषां क्रमशः अन्तःसम्बन्धाः प्रतिपादिताः। एतादृशी नेट्वर्किङ्ग् अत्र कृता वर्तते, जटिला व्यवस्था वर्तते। तेन कथम् अनुस्यूतत्वं वर्तते सर्वेषामपि तत्त्वानाम्, एतेषां तत्त्वानां ये अवान्तरभेदाः भवन्ति, ते अवान्तरभेदाः अपि परस्परम् अवान्तरभेदैः कथं संसर्ज्यन्ते इति एतादृश संश्लेषः अत्र प्रतिपादितः भवति। स च संश्लेषः निर्वोढव्यो भवति नाट्यप्रयोगे। तो कथं तादृशः संश्लेषः अस्माभिः निर्वोढव्यः इति व्यवस्था आचार्येण भरतेन नाट्यशास्त्रे प्रतिपादिता। तेन समग्रस्यापि नाट्यशास्त्रस्य महावाक्यत्वं भवति। एतादृशं गम्भीरं शास्त्रम् एतद् वर्तते। मोक्षधिः अत्र अन्ततः भवति, पुरुषार्थधिः अत्र अन्ततः अवश्यमेव स्यात्, अन्यथा तु नाट्यशास्त्रं निरर्थकं स्यात्। यदि पुरुषार्थधिः न जागर्ति नाट्यशास्त्रे प्रयुज्यमाने नाट्यशास्त्रे अधीते सति, तर्हि नाट्यशास्त्रस्य अध्ययनं सफलं न भवति। एतादृशं शास्त्रमिदं वर्तते। यथा वेदान्तशास्त्रे अधीते मोक्षधिः जागर्ति, अन्यथा तु शास्त्राध्ययनस्य प्रयोजनं न सिद्ध्येत। तथैव एतस्मिन् शास्त्रे अधीयमाने पुरुषार्थधीर् अवश्यमेव उदीयेत। नाट्यवेदस्य च प्रयोगे सति पुरुषार्थधीः अवश्यमेव भवेत् इति अत्र एतादृशं प्रतिपादनं विहितं। तर्कसङ्गततया तस्य सिद्धिः विहिता इति नाट्यशास्त्रस्य सर्वाङ्गीणत्वं महावाक्यायमानत्वं च अस्माभिः एवं प्रतिपादयितुं शक्यते। अत्र क्वचित् यानि तत्त्वानि सन्ति, तेषु तत्त्वेषु क्वचित् चत्वारो भेदाः विहिताः। यथा मूलरसानां चत्वारो भेदाः, अवान्तररसाः चत्वारः, विनयाः चत्वारः, वृत्तयः चतस्रः सन्ति, प्रवृत्तयः चतस्रः सन्ति, नायकाः चतुर्विधाः सन्ति, वाद्यान्यपि चतुर्विधानि सन्ति। शुशिरं ततं घनम् अवनद्धम्। अवनद्धवाद्यं तत्र विभत्सेन भयानकेन रसेन विशिष्य सम्बध्येत। घनं वाद्यं रौद्ररसेन आङ्गिकेन आर्भट्या वृत्त्या विशिष्य सम्बध्येत। शुशिरं यद्वाद्यं तत्र वर्तते वंशादिकं, तत्तु शृङ्गारेण रसेन आहार्येण कैशिक्या वृत्त्या विशिष्य सम्बध्येत। तो वाद्येषु अपि चतुर्विधेषु अयमेव अन्तःसम्बन्धः भवेत्, अयमेव क्रमः भवेत् इति चतुर्धा येषां तत्त्वानां विभाजनं कृतं। तेषु प्राधान्येन एतादृशाः सम्बन्धाः भवन्ति। आत्यन्तिकतया एतादृशः सम्बन्धो न भवति, किन्तु प्राधान्येन एतादृशाः सम्बन्धाः भवन्ति। तेन काचन सुसङ्गतिः नाट्यशास्त्रे च वर्तते। तो तया च सुसङ्गत्या एकान्वितिः भवति इति अस्माभिः ज्ञातुं शक्यते। क्वचिच्च पञ्चभेदाः बहूनां तत्त्वानां प्रतिपादिताः सन्ति। यथा पञ्चाङ्गमपि नाट्यं प्रतिपादितम्। अभिनयत्रयं गीतातोद्यं चेति पञ्चाङ्गं नाट्यं। पञ्च अवस्थाः प्रतिपादिताः। आरम्भः, यत्नः, प्राप्त्याशा, निताप्तिः, फलागमः इति पञ्च अवस्थाः सर्वैः ज्ञायन्ते। यत्किमपि नाट्यं भवति तस्मिन् नाट्ये कालिदासस्य नाटकं स्यात् अभिज्ञानशाकुन्तलं, भवभूतेः उत्तररामचरितं वा स्यात्, मुद्राराक्षसं वा स्यात्। तत्र नायकस्य इमा पञ्च अवस्थाः स्युः। आरम्भः तेन क्रियते, यत्नः तेन क्रियते, नेताप्ति भवति, फलस्य नेता आप्तिः तत्र निश्चीयते, प्राप्त्याशा भवति, फलागमः भवति इति पञ्च अवस्थाः। फलप्राप्तिः अन्तिमा अवस्था भवति इति पञ्चावस्था अवश्यं भवेयुः। नाटके यानि अन्यानि रूपकाणि सन्ति, तेषु क्वचित् द्वे अवस्थे स्युः, तिस्रो वा अवस्था स्युः, किन्तु साकल्येन पञ्च अवस्था भवन्ति। यथा पञ्च अवस्था भवन्ति तथैव पञ्च सन्धयः भवन्ति। मुखं प्रतिमुखं गर्भः विमर्शः उपसंहृतिः इति पञ्च सन्धयः भवन्ति। पञ्च अर्थप्रकृतयः भवन्ति। अर्थप्रकृतयः पञ्चावस्थाः समन्विताः। एताः पञ्च अर्थप्रकृतयः बीजबिन्दुपताका प्रक्रिय इति याः बीजबिन्दुपताकाख्या प्रक्रिय कार्यलक्षणाः इति पञ्च याः अर्थप्रकृतयः भवन्ति, ताः पञ्चभिः सन्धिभिः सम्बद्धाः भवन्ति। तेषां पञ्चानामपि अवान्तरभेदानाम् अवस्थानां ये पञ्चभेदाः, सन्धीनां ये पञ्चभेदाः सन्ति, अर्थप्रकृतीनां ये पञ्चभेदाः सन्ति, तेष्वपि
पारस्परिकता वर्तते, तेष्वपि परस्परसम्बन्धः भवति इति अत्र कश्चन विशिष्टः सम्बन्धः एतेषां तत्त्वानां वर्तते। तो तेन नाट्यं तत्र कथं सर्वाङ्गीणं भवति इति भरतमुनिः अत्र प्रतिपादयति। तो पञ्चानामपि सन्धीनां, पञ्चानामपि अवस्थानां, चतुस्रीणां वृत्तीनां, चतुस्रीणां प्रवृत्तीनां, चतुर्विधानां नायकानां, चतुर्विधानां मूलरसानां, चतुर्विधानाम् अवान्तररसानाम्, एतेषां सर्वेषां समावेशेन तत्र महावाक्यायमानं नाट्यं भवति, प्रयुज्यमानमपि नाट्यं महावाक्यं भवति। एतेषां प्रतिपादकं यत् शास्त्रं वर्तते तदपि महावाक्यायमानं भवति इति भरतमुनिना कथितं। तो तत्र अहम् 49तमे अध्याये याः कारिकाः सन्ति ताः पठामि। पञ्चसन्धि चतुर्वृत्ति चतुष्षष्ट्यङ्ग संयुतम्। अत्र अवान्तरभेदानां यः क्रमः वर्तते स तु चतुष्षष्टिपर्यन्तं निर्व्यूढः। यतो हि चतुष्षष्टि हस्ताः भवन्ति, चतुष्षष्टि संध्यङ्गानि भवन्ति। ते एतादृशं यत् जटिलं विभाजनं वर्तते, भेदानां या संख्या वर्तन्ते ता परस्परम् एवं सुसम्बद्धाः भवन्ति। यत् चत्वारः रसानां भेदाः अभिनयभेदैः सम्बद्धाः भवन्ति, वृत्तिभेदैः सम्बद्धाः भवन्ति, प्रवृत्तिभेदैः सम्बद्धाः भवन्ति। एवमेव पञ्च ये भेदाः भवन्ति सन्धीनाम्, अवस्थानाम्, अर्थोपक्षेपकानां, ते परस्परम् अनुस्यूताः भवन्ति, सम्बद्धाः भवन्ति। इति एतादृशी नेटवर्किंग, एतादृशम् अन्तर्जालम् अत्र निर्मितं वर्तते। एतेषां सर्वेषां 64 पर्यन्तं ये अवान्तरभेदाः सन्ति तेषाम् एतादृशम् अन्तर्जालं भवति यद् एकैकं पृथक् पृथक् ज्ञातुं न शक्यते। प्रतिपादनं तु तत्र विहितं, प्रयोगोऽपि तत्र विहितः वर्तते, किन्तु एकैकशः पृथक् पृथक् बोधो न जायते। अतएव पृथक् पृथक् समाधानं पञ्चानामपि प्रश्नानां न कृतं, पृथक् पृथक् निरूपणम् एकैकशः सर्वेषां तत्त्वानां न कृतं, यतोहि परस्परम् अनुस्यूतत्वं वर्तते। एके प्रतिपाद्यमाने अन्यस्य तत्त्वस्य तस्य स्वतः एव परापतनं भवति, एकेन असम्बद्धम् अन्यत् तत्त्वं न भवति इति कृत्वा समग्रमपि नाट्यशास्त्रं सुसम्बद्धं वर्तते। परस्परसम्बद्धता एतेषु तत्त्वेषु भवति इति कृत्वा एतेषां बहूनां तत्त्वानां साकल्येन सामग्र्येण तथा प्रतिपादनम् अत्र विहितं, येन महावाक्यायमानता अत्र स्फुटं जागर्ति। तो पञ्चसन्धि चतुर्वृत्ति चतुष्षष्ट्यङ्ग संयुतं, 36 लक्षणोपेतं, गुणालङ्कारभूषितं, महारसं महाभोगम् उदात्तवचनान्वितम्। अतएव एवं यदा अन्तःसम्बन्धः जागर्ति नाट्यशास्त्रस्य प्रतिपादने नाट्ये च प्रयुज्यमाने, तदा महारसस्य दशा तत्र भवति। तो महारसं भवति नाट्यं, तत्र महाभोगं भवति, आभोगः विस्तारः, तत्र अनन्तः विस्तारः तस्य भवति, उदात्तता तत्र जागर्ति, उदात्तं सर्वं तत्र भवति। तो अस्माभिः यद् चलचित्रम् अवलोक्यते, आधुनिकानि नाटकानि यानि अवलोक्यन्ते, तत्र एतादृशी महारसता, एतादृशः महाभोगः, एतादृशी उदात्तता तत्र न भवति। तो एतादृशस्य महाभोगस्य, महाविस्तारस्य, अनन्त्यस्य, एतादृशस्य महारसस्य, महारसदशायाः, एतादृश्याः उदात्ततायाः कथं प्रादुर्भावः स्यात् इति कृत्वा इयं तादृशी व्यवस्था शास्त्रे विहिता वर्तते। यद् रसानां परस्परसम्बन्धः अन्यैः तत्त्वैः, भावानां परस्परसम्बन्धः अन्यैः तत्त्वैः, अवस्थानां पञ्चानां सन्धीनां, पञ्चानाम् अर्थप्रकृतीनाम् अन्तःसम्बन्धः कथं तत्र अस्माभिः साधयितुं शक्याः इति भरतमुनिना प्रतिपादितं। तेन तत्र सर्वं यद् भवति तत् महद् भवति, पूर्णता तत्र जायते। तो उपनिषत्सु यत् प्रतिपादितं पूर्णात् पूर्णमिदं, पूर्णात् पूर्णमुदच्यते, पूर्णमिदं पूर्णात् पूर्णमुदच्यते इति नाट्ये प्रयुज्यमाने सर्वं पूर्णं भवति, नाट्यशास्त्रेऽपि सर्वं पूर्णं प्रतिपादितम् इति कृत्वा एतादृशं महारसं महाभोगम् उदात्तवचनान्वितं नाट्यं तत्र अस्माभिः अत्र प्रतिपादितं। तदेव अस्माभिः प्रयोक्तुमपि इष्टम्। एतत् सर्वम् अत्र सुसंश्लिष्टं भवति। तो महापुरुषसञ्चारं साध्वाचार जनप्रियम्। अतएव महापुरुषाणाम् अत्र प्रचारः भवति, पात्रत्वेन ते उदात्ताः नायकाः अत्र उपस्थाप्यन्ते, साधुजनाः अत्र उपस्थाप्यन्ते। सुश्लिष्टसन्धियोगम्, अत्र सन्धीनां
यद् विनियोजनं भवति मुखं प्रतिमुखं गर्भः विमर्श उपसंहृतिः इति पञ्चसन्धयो ये भवन्ति तेषामपि सुश्लिष्टः अत्र निर्वाहः भवति। तेन सर्वमपि नाट्यस्य सर्वमपि प्रयोगजातं सुखावहं भवति। एतादृशं नाट्यं भवति। एतादृशस्य नाट्यस्य निर्माणे प्रयोगे नटैः प्रयत्नः विधेयः। एतादृशस्य नाटकस्य रूपकस्य वा निर्माणे कविभिः प्रयत्नः विधेयः। एतादृशस्य नाटकस्य तत्र संधाने अवबोधे यत्नः नटैः विधेयः। ये नाट्यशास्त्रम् अध्येतुमिच्छन्ति तैरपि एतादृशस्य नाट्यशास्त्रस्य अवबोधाय यत्नो विधेयः इति कृत्वा अत्र सर्वं सुसमञ्जसं वर्तते इति अस्माभिः वक्तुं शक्यते। अभिनवगुप्तेन तु आगमदृष्ट्या नाट्यशास्त्रस्य महावाक्यता प्रतिपादिता। तस्य या शैवी दृष्टिर्वर्तते, शैवशास्त्रं तत्र नाट्यशास्त्रे कथं समन्वितं वर्तते, तो शैवशास्त्रस्य या षष्ठिप्रक्रिया वर्तते सा अत्र अनुस्यूता वर्तते इति अभिनवगुप्तः साधयति, तर्कसङ्गतदृष्ट्या साधयति। यतोहि 36 अध्यायाः सन्ति नाट्यशास्त्रे। शैवदर्शने च 36 तत्त्वानि प्रतिपादितानि। तो 36 अध्याय्याम् अस्यां शैवशास्त्र प्रोक्तानि 36 तत्त्वानि एकैकशः प्रतिफलितानि भवन्ति। तत्र आशयः एतद् भवति यद् यथा 36 तत्त्वेषु शैवशास्त्रसम्मतेषु समग्रापि सृष्टिः अनुस्यूता वर्तते। समग्रापि सृष्टिः तत्र वर्तते, 36त्मिका सृष्टिः वर्तते। तत्र सदाशिवः शिवः शक्तिः इति 11 तत्त्वानि तु भिन्नानि सन्ति। 25 तत्त्वानि सांख्यसम्मतानि तत्र सन्ति इति 36 तत्त्वानि शैवशास्त्रसम्मतानि सन्ति। तो तानि सर्वाण्यपि 36 तत्त्वानि नाट्यशास्त्रे आप्रथमाध्यायात् 36 अध्यायं यावत् एकैकशः गृहीतानि इति कृत्वापि महावाक्यता अस्य भवति इति अभिनवगुप्तः प्रत्यध्यायं साधयति। मया संक्षेपेण इदानीं समयः तथा नास्ति, संक्षेपेण प्रतिपाद्यते। शिवः शक्तिः सदाशिवः ईश्वरः सद्विद्या माया, मायायाः 5 कञ्चुकानि कला विद्या रागः कालः नियतिः इति 5 मायायाः कञ्चुकानि इति 11 तत्त्वानि शैवशास्त्रे विशिष्टानि सन्ति। अन्यानि यानि तत्त्वानि सन्ति तानि सांख्यसम्मतानि सन्ति। 5 इन्द्रियाणि सन्ति, मनः सन्ति, ज्ञानेन्द्रियाणि, कर्मेन्द्रियाणि सन्ति, महाभूतानि सन्ति, तन्मात्राः सन्ति इति 25 यानि तत्त्वानि, प्रकृतिः पुरुषः इति 25 तत्त्वानि यानि सन्ति तानि शैवशास्त्रेपि स्वीकृतानि। 11 तत्त्वानि तत्र अन्यान्यपि तत्र संयोजितानि सन्ति इति कृत्वा 36 तत्त्वानि शैवशास्त्रे स्वीकृतानि सन्ति। तो इदं नाट्यशास्त्रं काश्मीरदेशे विरचितं। तत्र शैवशास्त्रपरम्परा जागर्ति। सा च शैवशास्त्रपरम्परा समग्रेपि नाट्यशास्त्रे नाट्यप्रयोगे च तत्र प्रतिफलिता भवति इति एतेषाम् आचार्याणां दृष्टिर्वर्तते। तो आप्रथमाध्यायात् व्युत्क्रमेण 36तमं तत्त्वं तत्र वर्तते पृथ्वी, अनन्तरं जलं वर्तते, अनन्तरं च अग्निः वर्तते, अनन्तरं वायुः वर्तते, अनन्तरम् आकाशः इति व्युत्क्रमेण स्थूलात् सूक्ष्मं सूक्ष्मतरं सूक्ष्मतमं च तत्त्वं यावत् या यात्रा वर्तते सा यात्रा नाट्यशास्त्रे आप्रथमाध्यायात् 36 तत्त्वं यावत् भवति इति कृत्वा अभिनवगुप्तेन प्रत्यध्यायम् अयं क्रमः प्रतिपादितः। तो विश्वबीजप्ररोहार्थं मूलाधारतया स्थितं धर्तृशक्तिमयं वन्दे धरणीरूपम् ईश्वरम्। इयं धरित्री या वर्तते पृथ्वी सा तु 36तमं तत्त्वं वर्तते शैवशास्त्रे। तस्या प्रतिपादनं प्रथमे अध्याये विहितं। यतोहि नाट्यशास्त्रस्य आधारः प्रतिपादितः, तस्य प्रादुर्भावः कथं भवति इति प्रतिपादितं। प्रादुर्भावः कस्यापि भवति धरित्र्यामेव सर्वं प्ररोहति। तो नाट्यशास्त्रस्य या धरित्री वर्तते सा अत्र प्रथमे अध्याये प्रतिपादिता इति कृत्वा तत्र आधारभूतं तत्त्वं धरित्री तत्र संगच्छते। प्रथमे अध्याये एवमेव जलमूर्तिः या शिवस्य वर्तते तद्वितीयं तत्त्वं सा तु जलमूर्तिः शिवस्य प्रतिपादिता द्वितीये अध्याये। तो अनेन क्रमेण प्रत्यध्यायं कथं 36 तत्त्वानि नाट्यशास्त्रे समवेतानि सन्ति इति कृत्वा अस्य नाट्यशास्त्रस्य शैवी सृष्टिः समग्रापि सृष्टिः अत्र
अनुस्यूता वर्तते, ब्रह्मांड जातम अत्र समग्रम अनुस्यूतम वर्तते। तथैव नाट्यस्य प्रयोगेऽपि शैव शास्त्र सम्मता या सृष्टिर्वर्तते सा विश्राम्यति, समग्रापि सृष्टिः तत्र उन्मीलति नाट्ये प्रयुज्यमाने। अतएव नटस्य या अनुभूतिर्वर्तते, प्रेक्षकस्य या अनुभूतिर्वर्तते, कवेर्या अनुभूतिर्वर्तते, सा अनुभूति भिन्ना नास्ति शैव साधकस्य या अनुभूतिः। शिवात्मक शिव सायुज्यस्य या अनुभूतिः वर्तते तदनुरूपैव सा अनुभूतिः वर्तते। या कलानुभूतिः वर्तते, नाट्यानुभूतिः वर्तते, सा शिवानुभूतिरेव वर्तते, तस्या भिन्ना नास्ति इति तत्र प्रतिपादनम् अस्य आचार्यस्य वर्तते। सः अप्रतिमः व्याख्याकारः नाट्यशास्त्रस्य वर्तते। अतएव तस्य या व्याख्या वर्तते सा अस्माभिः विचारणीया वर्तते। तो अयमपि व्याख्या प्रकारः नाट्यशास्त्रे कथं महावाक्यता संगच्छते इति प्रतिपादनस्य वर्तते। तो इति मया कथं नाट्यशास्त्रस्य महावाक्यता संगच्छते इति विमर्शक्रमे प्रश्नपञ्चकस्य विचारः साकल्येन विहितः, 11 तत्त्वानां विचारः साकल्येन अत्र विहितः, तेषां नानाकोटयः परस्परं कथं सम्बद्धाः सन्ति इति विचारः अत्र साकल्येन विहितः इति सर्वाङ्गीणा दृष्टिः काचन वर्तते। सर्वं समन्वितं सुसमञ्जसं च अत्र नाट्यशास्त्रे विद्यते इति कृत्वा महावाक्यता अस्माभिः स्वीकरणीया इति विचारः कृतः। अभिनवगुप्तेन यः प्रस्तावः विहितः, यः विमर्शः विहितः, यत् शैवशास्त्रसम्मतं समग्रमपि जगत्, समग्रमपि ब्रह्माण्ड जातम् अत्र विश्राम्यति इति तेन साधितं, तस्यापि मतम् अत्र अस्माभिः विचारणीयम्। अत्रैव मया अत्र नाट्यशास्त्रस्य महावाक्यता विषये यः विचारः तस्य समाप्तिः विधीयते। भवद्भिः श्रुतं, यदि किञ्चित् भवतां तत्र पुरुषार्थधिः जागर्ति अनेन विवेचनेन तर्हि अहं धन्योऽस्मि। यथा मति यथा शक्ति मया विवेचनं विहितं, गम्भीरं विवेचनम् अभवत्। ये तत्र श्रोतारः सन्ति ते सर्वे धन्यवादार्हाः भवन्तः सर्वेपि। सर्वेभ्यो साधुवादान् वितरामि। अत्रैव मया विरम्यते।